मन्दं मन्दं मधुरनिनदैः वेणुं भाग्यम् अस्ति अस्माभिः सह सत्सङ्गे पुत्तिगे मठाधीशाः श्री श्री सुगुणेन्द्र तीर्थाः सन्ति। ते उडुपीतः आगतवन्तः। उडुपीक्षेत्रे श्रीमध्वाचार्यैः अष्टमठेषु स्थापितेषु पुत्तिगे मठः अन्यतमः। संस्कृतविषये स्वामिनां बहु आसक्तिः अस्ति। वयम् आदरेण तान् प्रार्थयामहे। वैष्णीमध्वधरार्चितं व्यासाय पवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। बुद्धिर्बलं यशोधेयं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमस्मरणात् भवेत्। पूज्याय राघवेन्द्राय नित्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः। शुभसायं सर्वेषां। महान् सन्तोषः संस्कृतज्ञानां मध्ये स्थातुं। भवन्तः सर्वे सौभाग्यशालिनः, संस्कृतसौभाग्यशालिनः। संस्कृतभाषा श्रेष्ठभाषा, श्रेष्ठजनानां भाषा। संस्कृतभाषा सम्भाषणेन वयं श्रेष्ठाः भवामः। सर्वदा श्रेष्ठजनाः यां भाषाम् उपयुज्यन्ते, भाषायां तया व्यवहारः भवति, तदानीं प्रेस्टीज् इति भावना वर्तते। ततोपि अधिकं प्रेस्टीज् संस्कृतभाषायाम् अस्ति। कारणं संस्कृतभाषा सर्वभाषाणां मूलम्। संस्कृतभाषा सर्वभाषाणां जननी। संस्कृतभाषा सर्वश्रेष्ठभाषा। अन्याः भाषाः प्रादेशिकभाषाः। जगति सहस्राधिकभाषाः सन्ति। मनुष्यभाषाः सहस्राधिकभाषाः। तादृशसर्वभाषाणां जननी संस्कृतम्। इंडिया मध्ये अस्माकं कर्नाटकराज्ये उडुपि मध्ये एका भाषा वर्तते, केवलम् उडुपि मध्ये तुळुभाषा, केवलं जिल्लाभाषा। कर्नाटकमध्ये कन्नडभाषा वर्तते, राज्यभाषा। भारतमध्ये राष्ट्रभाषा हिंदी भाषा। तुळुभाषा केवलं जिल्लाभाषा, कन्नडभाषा राज्यभाषा, हिंदी भाषा राष्ट्रभाषा, आंग्लभाषा अन्ताराष्ट्रीय भाषा। परन्तु संस्कृतभाषा अन्तर्लोक। यदि स्वर्गगमन इच्छा वर्तते, संस्कृतभाषा अध्ययनम् आवश्यकम्। यदि संस्कृतभाषा नास्ति, स्वर्गलोकस्य वीसा नास्ति। यदि इंग्लिश नास्ति, अमेरिका देशस्य वीसा कष्टम्। यदि संस्कृतं नास्ति, स्वर्गलोके व्यवहारः न भवति। अतः संस्कृतभाषा विश्वभाषा। अन्याः भाषाः परिमितभाषाः। संस्कृतभाषा अपरिमितभाषा। सर्वभाषाणां मूलमपि वर्तते। सर्वाः भाषाः संस्कृतभाषया आगताः। न केवलं भारतीयभाषाः, परन्तु
आङ्ग्लभाषायामपि संस्कृतभाषायाः पूर्णप्रभावः वर्तते। पश्यन्तु, संस्कृतभाषायाः पिता आङ्ग्लभाषायां फादर्, संस्कृतभाषायाः माता आङ्ग्लभाषायां मदर्, संस्कृतभाषायाः भ्राता आङ्ग्लभाषायां ब्रदर्, संस्कृतभाषायाः स्वसा आङ्ग्लभाषायां सिस्टर्, संस्कृतभाषायाः सूनुः आङ्ग्लभाषायां सन्। पिता, फादर्, माता, ब्रदर्। संस्कृतभाषा मूलं समग्रम् आङ्ग्लकुटुम्बं संस्कृतभाषया आगतम्। अतः अन्ताराष्ट्रीयभाषायाः जननी संस्कृतभाषा, अन्तर्लोकीयभाषा। अतः संस्कृतभाषा सर्वश्रेष्ठभाषा वर्तते। अन्याः भाषाः साङ्केतिकभाषा। साङ्केतिकभाषा नाम मनुष्यनिर्मितभाषा। मिलिटरी मध्ये साङ्केतिकभाषा वर्तते। प्रतिदिनं भाषा चेञ्ज् कुर्वन्ति। तत्र गुप्ता सम्भाषणार्थं साङ्केतिकभाषा, मनुष्यनिर्मितभाषा। परन्तु संस्कृतभाषा साङ्केतिकभाषा न, सहजभाषा, शाश्वतभाषा। वेदे अपि संस्कृतभाषा वर्तते। वेदेषु समस्तग्रन्थाः, शास्त्रग्रन्थाः संस्कृतभाषा। भगवद्गीता, भागवतं, पुराणानि, उपनिषदः, सर्वे भागवतं, सर्वे अपि ग्रन्थाः संस्कृतभाषायाम्। अतः संस्कृतभाषा शाश्वतभाषा, संस्कारयुक्तभाषा संस्कृतभाषा। संस्कृतशब्दस्य अर्थः कः? संस्कारयुक्त इत्यर्थः। संस्कृत शब्दस्य अर्थः संस्कारयुक्तभाषा। यदि संस्कारः वर्तते तदानीं तत्र शक्तिः अधिका वर्तते। पेट्रोलियं वर्तते, पेट्रोलियं पदार्थस्य संस्कारकरणेन तदनन्तरं पेट्रोल् अधिकशक्तिः भवति। विमानार्थम् अधिकसंस्कृतपेट्रोल् आवश्यकं, तदानीं विमानं धावति। यदि पेट्रोलियं तैलस्य संस्कारः नास्ति, विमानयानं न शक्यते। यदि संस्कारः अधिकः वर्तते, पवर् अधिकः भवति। संस्कारः न्यूनः वर्तते, पवर् नास्ति। शब्दाः संस्कृतभाषायाम् उच्यन्ते तदा अर्थस्य साक्षात् सम्बन्धः भवति। यदि अन्यभाषासु प्रयोगः भवति, अर्थस्य सम्बन्धः न भवति। अतः संस्कृतभाषायां वस्तूनां साक्षात् सम्बन्धः वर्तते। औत्सर्गिकस्तु शब्दस्य अर्थेन सम्बन्धः उपनिषत्सु उच्यते। अतः संस्कृतभाषा अत्यन्तसंस्कारयुक्तभाषा, वस्तुनः साक्षात् सम्बन्धयुक्तभाषा, देवभाषा, वेदभाषा, पवित्रभाषा, पुण्यकरभाषा। एकः शब्दः सुष्ठुः प्रयुक्तः स्वर्गे लोके कामधुक् भवति। संस्कृतभाषाव्यवहारेण पुण्यम् आगच्छति। अन्यभाषाव्यवहारेण केवलं व्यवहारः भवति, पुण्यं न। संस्कृतभाषाव्यवहारेण पुण्यमपि आगच्छति। अतः पूजासमये संस्कृतभाषया पूजा भवति। पुण्यकरभाषा। महत् आश्चर्यम्, आङ्ग्लभाषायां पुण्यशब्दस्य पर्यायशब्दः एव नास्ति। आङ्ग्लभाषायां पुण्यशब्दस्य ट्रान्स्लेशन् कुर्वन्ति, पापशब्दस्य वर्तते सिन्। पापशब्दस्य ट्रान्स्लेशन् सिन् इति, पुण्यशब्दस्य ट्रान्स्लेशन्। आङ्ग्लभाषायां पुण्यशब्दः एव नास्ति। कुतः पुण्यम्? अतः पुण्यकरभाषा संस्कृतभाषा, श्रेष्ठभाषा। तादृश संस्कृतभाषायाः
अध्ययनम् अत्यन्तम् आवश्यकं। भारतीयानां सम्पत् संस्कृतभाषा। इदानीं कंप्यूटर् यन्त्रस्य अतिप्रियभाषा संस्कृतभाषा इति संशोधनं कृतम्। अतः कंप्यूटर् युगे यदि संस्कृतज्ञाः भवामः कंप्यूटर् प्रियाः वयं भवामः। अतः संस्कृतभाषा अध्ययनेन सर्वभाषाणाम् अध्ययनं सुलभं भवति। मया आङ्ग्लभाषा अध्ययनं न कृतं, परन्तु आङ्ग्लभाषायां व्यवहारं करोमि। केवलं संस्कृतभाषा अधीता, तदनन्तरं सुलभेन आङ्ग्लभाषा अधीता। संस्कृतभाषा अध्ययनेन आङ्ग्लभाषा अध्ययनं सर्वभाषा अध्ययनं सुलभं भवति इति न मया उच्यते। मया गतवर्षे लण्डन् गतं। तत्र साटन् मध्ये मया स्थितं। तत्र समीपे एका शाला, हिब्रू भाषा शाला आसीत्। मया शाला अध्यापकानां दर्शनं कृतं। ते उक्तवन्तः अस्मिन् वर्षे अस्माकं हिब्रू भाषाशाला संस्कृतभाषाशाला भवति। कारणं पृष्टं। तदानीं कारणम् उक्तं, हिब्रू भाषया संस्कृतभाषा अध्ययनेन अन्यभाषा अध्ययनं सुलभं भवति इति अस्माभिः एवम् अनुभूतम्। अतः हिब्रू भाषाशालां वयं क्लोस् कृत्वा संस्कृतभाषाशालां प्रारम्भं कुर्मः इति लण्डन् मध्ये साटन् मध्ये उक्तम्। मासत्रयपूर्वं मया एप्रिल् मध्ये आस्ट्रेलिया गतं। तत्र मेल्बर्न् मध्ये संस्कृतशाला सन्दर्शनं कृतं। 50 वर्षेभ्यः संस्कृतशाला प्रचलति। सर्वेषां संस्कृत अभ्यासः भवति। तैः उक्तं, बहु जनाः आगच्छन्ति, संस्कृतभाषाध्ययनेन अतीव ज्ञानं भवति। ते तावत् न भारतीयाः, ब्रिटिश् जनाः न भारतीयाः। ते वदन्ति संस्कृतभाषाध्ययनेन सर्वभाषाध्ययनं सुलभं भवति। कारणं संस्कृतभाषा सिस्टमेटिक् भाषा, अतीव संस्कारयुक्तभाषा। अतः सर्वभाषा अध्ययनं सुलभम्। अतः संस्कृतभाषा पुण्यकरभाषा, विश्वभाषा, सर्वश्रेष्ठभाषा, संस्कारयुक्तभाषा, वैज्ञानिकभाषा, सुलभभाषा, मधुरभाषा, सुललितभाषा, मनोज्ञभाषा, मनोहरभाषा। अतः संस्कृतभाषा अध्ययनं सर्वैः कर्तव्यं। भवन्तः इदानीं बहु भाग्यशालिनः। कारणम् अत्र संस्कृतभाषा अध्ययनं कृतं। तादृश अध्ययनं पुनः कण्टिन्यू कुर्वन्तु। पुनः संस्कृतभाषा अध्ययनं प्रचलत् भवतु। तेन अतीव शुभं भवति, पुण्यं भवति इति वयम् अतीव सन्तुष्टाः। अहं तावत् संस्कृतभाषायां 12 वर्षपर्यन्तं वेदाः, उपनिषदः, वेदान्तः, तर्कशास्त्रं, मीमांसाशास्त्रं, व्याकरणशास्त्रं सर्वं शास्त्रम् अधीतवान्। तेन मया अनुभूतं, संस्कृतभाषाध्ययनेन मया अन्यभाषा अध्ययनं सुलभम् इति मया अनुभूतं। तादृशप्रयोजनं भवन्तः अपि प्राप्नुवन्तु इति वयम् आशास्य अत्र क्यालिफोर्निया मध्ये संस्कृतभाषा अध्ययनार्थं यदि शिबिरं प्रचलति तदतीव स्तुत्यं वर्तते, अतीव अभिनन्दनीयं वर्तते इति वयं सन्तोषम् अत्र व्यक्तं कुर्मः। अस्माकं गोविन्दमहोदयः बहु समयात् मया 97 मध्ये 97 मध्ये क्यालिफोर्निया 17 वर्षात् पूर्वं तदानीमपि तस्य शिबिरं प्रति संस्कृतसम्भाषणं 97 मध्ये। तदनन्तरम् इदानीं प्रतिवर्षम् आगम्यते। अस्माकम् अत्र मूलस्थानं कृष्णवृन्दावनम् इति सैनोजे मध्ये वर्तते। तत्रापि प्रतिनित्यं पूजा, भगवद्गीता, होमहवनादिकं प्रचलति।
सर्वेपि भवन्तः तत्र आगच्छन्तु। श्रीकृष्णवृन्दावनमध्ये संस्कृतप्रचारार्थं विशेषः प्रोत्साहः वर्तते। सर्वेषामपि भवतां श्रीकृष्ण अनुग्रहः भवतु इति प्रार्थनापि क्रियते। यदा इण्डिया भारतम् आगम्यते तदानीम् उडुपिम् आगच्छन्तु, कृष्णदर्शनं कुर्वन्तु। अस्माकं गीतामन्दिरं वर्तते, समग्रभगवद्गीता शिलामध्ये स्थापिता वर्तते। गीतामन्दिरदर्शनं कुर्वन्तु, श्रीकृष्णस्य अनुग्रहं प्राप्नुवन्तु इति आशास्य वयं विरमामः। रामायण रमणीय कथा अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना व्यास विरचिता गणेश लिखिता महाभारते पुण्यकथा कौरव पांडव संग्रामहिता नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कुरुक्षेत्र समराङ्गणगीता विश्ववन्दिता भगवद्गीता अमृतमधुरा कर्मदीपिका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कविकुलगुरुरवर सोमेश च ऋतुरघुकुमार कविता विक्रमशाकुन्तलमालविका नैव क्लिष्टा न च कठिना नैव क्लिष्टा मन्दं मन्दं मधुरनिनदैः वेणुम् आपूरयन्तम्